श्री आञ्जनेयस्तोत्रम्। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्रकरालम् रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तवेतालवेद्यम् रं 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 रक्षसंसं सकलदिशयशं रामदूतं नमामि। खं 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 खड्ग अष्टं विषजवहरणं वेदवेदङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाश खं खं खल्पल्पवृक्षं मणिमयमकुतं मायमायस्वरूपम् खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपुजर्चितङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आनि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिस्तुतं शत्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपम् सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरत्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 मत्तहासं सुरवरनिलयं ऊर्ध्वरोमं करालम् हं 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 हंसहंसं सकलदिशयशं रामदूतं नमामि। इति श्री आञ्जनेयस्तोत्रं सम्पूर्णम्।